A very warm welcome to your own channel, Mr. Larger. In this video, we are going to recite a very powerful prayer which is known as Rinmochak Mangal Srotram. This is given in Iskanda Puran and is very, very powerful prayer which helps to overcome from debt problem. So if anyone is not getting job, if anyone is suffering from debt, if anyone is facing continuous loss in business, then it is good to recite this Rinmochak Mangal Srotram daily as much as possible. In this video, we will know the vinyog of this srotra. We will also chant 21 mantra of Lord Mangal. So now let's begin with Viniyoga. Viniyoga Om Asya Shri Bhom Srotrasya Shri Gargarishi Trishtup Chandaha Mangalo Devata Rinharne Dhanaprapyathe Cha Viniyoga. Rishi Adinyas. ओम श्री गर्गऋषे नमः शिरसि त्रिष्टुप छंदसे नमः मुखे मंगल देवताय नमः हृदि ऋण हरणे धन प्राप्त्यर्थे च विनियोगाय नमः अंजलो। ध्यान मंत्र रक्तांबरो रक्तवापुः किरीटी चतुर्भुजो मेषगदो गदाभृत धरसुतः शक्तिधरश्च शूली सदा मम स्याद वरदः प्रशान्तः। ओम क्रां क्रीं क्रों सह मंगलाय नमः। मंगलो भूमि पुत्रश्च ऋण हर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारकोऽयमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसंभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहं। श्रोत्रमंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष ऋणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये रिपमृत्यवः भयक्लेश नमस्तापा नशयन्तु मम सर्वदा। अतिवक्त्र दुरारार्ध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यम् रुष्टो हरसि तक्षणात्। विरिञ्चिष्क्रविष्णुनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रां देहि धनं देहि त्वामसिनि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रुणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौतिः च धरासुतं महतीं श्रियमाप्नोति ये परो धनदो युवा। इति श्रीस्कन्दपुराणे भार्गव प्रोक्तं ऋणमोचन मंगलस्रोत्रं सम्पूर्णम्। ॐ क्रां क्रीं क्रों सह मंगलाय नमः।
ॐ क्रां क्रीं क्रों सह भूमिपुत्राय नमः। ॐ क्रां क्रीं क्रों सह ऋणमहर्ते नमः। ॐ क्रां क्रीं क्रों सह धनप्रदाय नमः। ॐ क्रां क्रीं क्रों सह स्थिरासनाय नमः। ॐ क्रां क्रीं क्रों सह महाकायाय नमः। ॐ क्रां क्रीं क्रों सह सर्वकर्मावराधाय नमः। ॐ क्रां क्रीं क्रों सह लोहिताय नमः। ॐ क्रां क्रीं क्रों सह लोहिताक्षाय नमः। ॐ क्रां क्रीं क्रों सह सामगाना कृपाकराय नमः। ॐ क्रां क्रीं क्रों सह धरात्मजाय नमः। ॐ क्रां क्रीं क्रों सह कुजाय नमः। ॐ क्रां क्रीं क्रों सह भौमाय नमः। ॐ क्रां क्रीं क्रों सह भूतदाय नमः। ॐ क्रां क्रीं क्रों सह भूमिनन्दनाय नमः। ॐ क्रां क्रीं क्रों सह अङ्गारकाय नमः। ॐ क्रां क्रीं क्रों सह यमाय नमः। ॐ क्रां क्रीं क्रों सह सर्वरोगापहारकाय नमः। ॐ क्रां क्रीं क्रों सह वृष्टिकर्त्रे नमः। ॐ क्रां क्रीं क्रों सह आपर्धत्रे नमः। ॐ क्रां क्रीं क्रों सह सर्वकामफलप्रदाय नमः। ॐ शान्तिः शान्तिः शान्तिः।